श्री परमात्मने नमः। श्रीमन् भगवद् गीता अथ सप्तमो अध्यायः। श्री भगवान् उवाच, मय्यासक्त मनः पार्थ योगं युञ्जन्मदाश्रयः, असंशयं समग्रं मा यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानमिदं वक्ष्याम्यशेषतः, यज्ञात्वा नेह भूयोऽन्य ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यत्तति सिद्धये, अत तामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च, अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यं प्रकृतिं विद्धि मे परां, जीवभूतं महाबाहो ययेदं धार्यते जगत्। एतद्योनिनिभूतानि सर्वानित्युपधारय, अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोतं श्रुत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः, प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो, जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं, बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं, धर्म्याविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च, ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावे रेभिः सर्वमिदं जगत्, मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैविरोषा गुणमयी मम माया दुरत्यया, मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रबध्यन्ते नराधमाः, मायया परतज्ञाना असुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोर्जुन, आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते, प्रियो हि ज्ञानिन्योत्तमः
इत्यर्थ महं स च मम प्रियः। उदराः सर्व एवेते ज्ञानित्वात्मैव मे मतम्। आस्तितः स हि युक्तात्मा मामेवानुत मां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रबध्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामेस्तेस्ते रतज्ञानाः प्रबध्यन्तेऽन्यदेवताः। तं तं नियममास्थाय प्रकृत्या नियता स्वयः। योऽयं यं यं तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्येव विहितान्नितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः। परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढोऽयं नाभिजानाति लोको माम जमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेदन कश्चन। इच्छा द्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां। ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये। ते ब्रह्म तद्विदुः कृत्स्न मध्यात्मं कर्म चाखिलम्। साधिभूतादिदैवं मां साधियज्ञं च ये विदुः। प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।